श्री हनुमत रक्षा स्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटले कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकालये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्विक्षणकोदण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्री हनुमत रक्षा स्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटले कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकालये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्विक्षणकोदण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्री हनुमत रक्षा स्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटले कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिशङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकालये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्विक्षणकोदण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्री हनुमत रक्षा स्तोत्रं सम्पूर्णम्।
वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटले कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिसङ्कासमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकालये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्विक्षणकोदण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्री हनुमद्रक्षास्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटले कृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिसङ्कासमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकालये मारुतात्मजम् वामहस्ते महाकृच्छ्रदशास्य करमर्दनम् उद्यद्विक्षणकोदण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्री हनुमद्रक्षास्तोत्रं सम्पूर्णम्।